इदीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नाम् सहस्रं दिव्यानामशेषेण प्रकीर्तितम् यैदं शृणुयान् नित्यं यश्चापि परिकीर्तयेत् न शुभम् प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्त गोब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धस्य क्षुद्रत् सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म सर्थार्थी चमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात्तया सदोत्थाय शुजिस्त सहस्रम् वासुदेवस्य नाम्नामेतत्र कीर्तयेत् यश प्राप्नोति विपुलम् याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेय प्राप्नोत्यनुत्तमम्